हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुंच प्रणमामि पुनः पुनः। उपस्थिताः समेऽपि छात्राः आचार्याः, अद्य अहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। अद्य द्विसप्ततिः कारिका अथ च त्रिसप्ततिः कारिका भविष्यति। तत्र कारिका विद्यते तद्वर्णव्यतिरेकेण पदमन्यत् न विद्यते वाक्यं वर्णपदाभ्याञ्च व्यतिरिक्तं न किंचन। इतः पूर्वं कारिकाद्वयमाध्यमेन वर्णानाम् एकत्वं, पदस्य एकत्वं, वाक्यानाञ्च एकत्वं साधितं वर्तते। तत्र वाक्यानाञ्च अनेकत्वेपि पदस्य एकत्वे स्वीकृते वर्णभिन्नं पदं वर्णपदभिन्नञ्च वाक्यं स्यात्, इयं शंका वर्तते मनसि। अस्याः एव शंकायाः अस्यैव प्रश्नस्य समाधानं कर्तुम् इदं पद्यं लिखितं वर्तते यत् तद्वर्णव्यतिरेकेण इति। अस्य पद्यस्य अन्वयः, अस्याः कारिकायाः अन्वयः एवं भवति यद् तत्पदं वर्णव्यतिरेकेण अन्यत् न विद्यते, वाक्यञ्च वर्णपदाभ्यां व्यतिरिक्तं किंचन न। तात्पर्यं यद् पदं वर्णव्यतिरेकेण अन्यत् न विद्यते, अर्थात पदं वर्णस्वरूपमेव समुदायस्य अनतिरेकात्। समुदायः प्रत्येकैः भिन्नः न भवति, किन्तु अवयवयुक्तः एव अवयवी भवति। यद्यपि अस्मन् मते अवयवावयविनोः मध्ये भेदः वर्तते, अवयवातिरिक्तः समुदायः, किन्तु इदानीं दर्शनान्तरमतमाश्रित्य प्रतिपादयति आचार्यः यद् अवयवातिरिक्तः समुदायः यतः न भवति, समुदायस्य प्रत्येकानतिरेकात् एवं अतः वर्णव्यतिरेकेण पदे अन्यत् किमपि न विद्यते। तत् अर्थात् वर्णरूप अवयव विभागवत्। वर्णरूप अवयव विभागवत् किम भवति? तो वर्णरूप अवयव विभागवत् पदं भवति। तस्मिन् पदे वर्णरूप अवयव विभागवत् यत् पदं, तस्मिन् पदे वर्णव्यतिरेकेण वर्णभिन्नरूपेण अन्यत् वस्त्वन्तरं न विद्यते। मात्र क्रमजन्म वर्णमात्रं हि तत्। क्रमजन्म वर्णमात्रं हि तत् विद्यते अन्वय व्यतिरेक बलात्। यथा घट इति पदं, घटित्यस्मिन् पदे या घट इति पदं वर्ण रूप विभागवत् विद्यते। यतोहि अत्र वर्ण विभागः घकारः अकारः टकारः अकारः इति वर्ण विभागः। तो वर्ण विभागवत् यत् घटपदमिति विद्यते, तस्मिन् घटपदे वर्णव्यतिरेकेण वर्णभिन्नरूपेण अन्यत् वस्तु किमस्ति? वर्णः एव विद्यते, वर्णातिरिक्तं वर्ण समुदाय रूपे पदे
अन्यत् किमपि नास्ति। मात्र वर्णानां क्रमः एव विद्यते। क्रम जन्म वर्णमात्रं हि पदं भवति। क्रम जन्म वर्णमात्रं हि पदं भवति। कस्मिन्नपि पदे वर्णानां क्रमः भवति। येन क्रमेण वर्णानाम् अभिव्यक्ति यः क्रमः तत् क्रमम् आश्रित्यैव पदं भवति। यथा सरः विचारणीयः वर्तते। सरः इति शब्दे यावन्तः वर्णाः विद्यन्ते तावन्तः एव वर्णाः रसः इति शब्देपि विद्यते। यावन्तः वर्णाः नदी शब्दे विद्यते तावन्तः एव वर्णाः दीन शब्दे विद्यते। किन्तु मात्र तत्र अभिव्यक्तिक्रमस्य भेदः। दीनिति शब्दे वर्णानां यः अभिव्यक्तिक्रमः, नदी शब्दे वर्णाः ते एव सन्ति किन्तु क्रमः भिन्नः वर्तते। अतएव अर्थपरिवर्तनं भवति। एवं सति पदे वर्णातिरिक्तम् अन्यत् किमपि न विद्यते। एवमेव वाक्यमपि वर्णपदाभ्यां व्यतिरिक्तम् अन्यत् किमपि वस्त्वन्तरं न विद्यते। वाक्येपि वर्णपदाभ्यां भिन्नम् अन्यत् किमपि वस्त्वन्तरं न विद्यते। किन्तु वर्णपद अभिन्न रूपमेव वाक्यम्। यथा वर्णाभिन्नरूपमेव पदं तथा वर्णपदाभिन्नरूपमेव वाक्यं भवति। सिद्धान्तः समुदायस्य प्रत्येक अनतिरेकात्। तो समुदायात् अवयवात् समुदायः भिन्नः न भवति। अयं सिद्धान्तः वैयाकरणानां नास्ति। अयं सिद्धान्तः दर्शनान्तरीयाणाम्। अतः इदानीं दर्शनान्तरीयं मतम् उपस्थापयति आचार्यः, अनन्तरं स्वमतस्य उपस्थापनं करिष्यति। तात्पर्यमिदं विद्यते यद् न्यायनये क्रमजन्मनाम् उच्चरितप्रध्वंसिनां वर्णानाम् उच्चरितप्रध्वंसी अर्थात उच्चरितप्रध्वंसिनां वर्णानां नश्यताम् उत्पाद्यमानानां वस्तुतः युगपद अवस्थानं न संभवति। अर्थात यस्मिन् मते वर्णाः क्रमेण उत्पद्यन्ते नश्यन्ति च। यथा घट शब्दः प्रथम क्षणे वर्णोत्पत्तिः, द्वितीय क्षणे तस्य स्थितिः, तृतीय क्षणे तस्य नाशः। घटः इत्यस्मिन् शब्दे वर्णचतुष्टयं। तत्र प्रथमः यः घकारवर्णः तस्य वर्णस्य यत्कालावच्छेदेन उत्पत्तिः, यस्मिन् काले तस्य उत्पत्तिः भवति, सः कालः अकारस्य उत्पत्तियः कालः तत्कालस्य सः कालः तृतीयक्षणात्मकः विद्यते। घकारः अकारः टकारः इति। येन व्यापारेण वर्णानाम् उच्चारणं तेनैव व्यापारेण वर्णानां विनाशः अपि तन्मते। एवं सति टकारोत्पत्ति काले प्रथमः यः उत्पत्तिभूतः उत्पत्त्याश्रयः
घकारः सः घकारः नश्यति। एवं सति वर्णसमुदायः कदापि न तन्मते भवितुं शक्नोति। येषां मते वर्णसमुदायः कदापि न भवितुं शक्नोति तन्मते वर्णसमुदायरूपं यत् पदं तस्य पदस्य प्रत्यक्षोपपत्तिर्न भविष्यति। अर्थात पद प्रत्यक्षानुपपत्तिः। यदि वर्णसमुदाय रूपं पदं स्वीक्रियते अर्थबोधः कथं भविष्यति इति अन्यः विचारः, अन्या कथा वर्तते। किन्तु उच्चरित प्रध्वंसिनां वर्णानाम् एककालावच्छेदेन वर्णसमुदायस्य असंभवात् वर्णसमुदाय रूपं यत् पदं तत् पदस्य प्रत्यक्षोपपत्तिर्न भविष्यति पद प्रत्यक्षानुपपत्तिरिति। एवमेव मीमांसानयेपि वर्णवाक्यपदात्मकः नित्यः शब्दः आश्रियते मीमांसकैः। अमुम दोषं मनसि निधाय एव मीमांसकैः वर्णपदवाक्यात्मकः नित्यः शब्दः इति स्वीकृतः। अर्थात वर्णः नित्यः, यदा वर्णः नित्यः तद्वद वर्णसमुदायात्मकं यत् पदं तदपि नित्यम्। एवं च वर्णपद समुदायात्मकं यद् वाक्यं तदपि नित्यमिति स्वीकृतं। यतो हि वर्णानाम् अनित्यत्ववादिनां मते पदस्य प्रत्यक्षात्मकं ज्ञानम् अथ च पदसमूहरूपवाक्यस्य प्रत्यक्षात्मकं ज्ञानं न भवितुमर्हति। यतो हि तर्कभाषायां लिखितम् एकं वाक्यं वर्णसमूहः पदं पदसमूहो वाक्यमिति। तो वर्णसमूहः पदमिति यन्मते वर्णसमूहः एव न भवितुमर्हति। एक कालावच्छेदेन वर्णसमूहः एव न भवितुं शक्नोति तन्मते कथं वर्णसमूहः पदमिति भवितुं शक्नोति। यतो हि तेषाम् अयमेव पन्थाः, अयमेव मार्गः, इयमेव रीतिः। यद् प्रथमक्षणे उत्पन्नः वर्णः द्वितीयक्षणे तस्य स्थितिः, तृतीयक्षणे तस्य नाशः। अस्यां स्थितौ एककालावच्छेदेन वर्णसमुदायस्य अप्रसिद्धत्वात् एककालावच्छेदेन वर्णसमुदायस्य असंभवात् वर्णसमुदायात्मकं यत् पदं तत् पदस्य प्रत्यक्षानुपपत्तिः स्यात्। अतः अमुं दोषं मनसि निधाय मीमांसकैः वर्णः नित्यः वर्णः इति स्वीकृतः। एवमेव वर्णसमूहात्मकं यत् पदं तदपि नित्यं, वर्णपदसमूहात्मकं यच्च वाक्यं तदपि नित्यमिति स्वीकृतम्। अपि च न्यायनये यथा विजातीय पृथ्वी जलादिद्रव्यभेदे सत्यपि नवद्रव्याणि भवन्ति तन्मते नवद्रव्याणि भवन्ति तत्र जलद्रव्यात् भिन्नं पृथिवीद्रव्यमिति। जलद्रव्यात् भिन्नं पृथिवीद्रव्यम् इति वर्तते। किन्तु जलद्रव्यात् पृथिवीद्रव्यस्य भिन्नत्वेपि स्वगतसजातीयभेदरहितः विभुः नित्याकाशः विद्यते इति तैः स्वीक्रियते। नवद्रव्याणि तेषु द्रव्येषु सर्वे जानन्ति यत् पृथिवीद्रव्यापेक्षया जलद्रव्यं भिन्नं। तत्र जलपृथिव्ययोर्मध्ये भेदसत्त्वेपि आकाशात्मकं यत् द्रव्यं तद्द्रव्यं तु स्वगतसजातीयभेदरहितं वर्तते। आकाशः विभुः
नित्यः स्वीकृतः तद्वदेव मीमांसकनयेपि विजातीय कवर्णादिभेदेपि काखा इत्यनयोर्मध्ये परस्पर भेदेपि स्वगत सजातीय भेद शून्य विभु नित्य वर्णानां स्वीकारः कर्तव्यः। पुनः कथयामि, न्यायनये नवद्रव्याणि तेषु द्रव्येषु पृथिवी जलद्रव्ययोः मध्ये परस्पर भेदेपि तन्मते स्वगत सजातीय भेद रहितः विभुः नित्यः एकः आकाशात्मकं द्रव्यं यथा तैः स्वीकृतं तथैव भट्टमीमांसकाः अपि घट इत्यस्मिन् शब्दे कवर वर्णभेदेपि घटादि शब्दे परस्पर वर्णभेदेपि विजातीय कवर्णादिभेदेपि स्वगत सजातीय भेद शून्य विभु नित्य वर्णानां स्वीकारः कर्तव्यः इति। भवतु ककार खकारयोर्मध्ये भेदः, किन्तु ककारः सजातीय विजातीय स्वगत भेद शून्यः। ककारः ककार खकारयोर्मध्ये अथवा एवं वक्तुं शक्नुमः यद् वर्णानां परस्पर भिन्नत्वेपि एकस्य वर्णस्य स्वगत सजातीय विजातीय स्वगत भेद शून्यः वर्तते, अतः नित्यः इति। एवं सति वर्णानाम् अभिव्यक्तिः भवति। हृदय कंठादिदेशावच्छेदेन क्रम जन्मभिः तत्तद् स्थानाभिहत वायुजनित ध्वनिभिः अभिव्यक्तिर्भवति वर्णस्य। कंठादिदेशावच्छेदेन क्रमजन्मभिः तत्तद् स्थानाभिहत वायुजनित ध्वनिभिः वर्णानाम् अभिव्यक्तिः भवति। एवं सति यदा वर्णानाम् उत्पत्तिर्न भवति, वर्णानाम् अभिव्यक्तिः भवति, तदा वर्णः नित्यः। यदा वर्णः नित्यः तदा वर्णसमुदाय रूप पदस्य वर्णपद समुदाय रूप वाक्यस्य च विद्यमानत्वेन प्रत्यक्षम् उपपद्यते। तत्र प्रत्यक्षोपपत्तौ न काचित् विप्रतिपत्तिरिति। अतः एवं रीत्या नास्ति वर्णातिरिक्तं पदम् इति सिद्धं भवति। अथ च वर्णपदातिरिक्तं वाक्यमपि नास्ति। यत् वर्णः नित्यः इति स्वीकारे अयमपि दोषः भवितुं शक्नोति। यद् वर्णानाम् अनेके वर्णाः, अतः तत्र द्वैतापत्तिः इति वक्तुं शक्नुमः। किन्तु वर्णानाम् अनेकत्वेपि तत् समुदायस्य ऐक्यात् वर्णाः अवयवाः अनेके अवयवाः सन्ति, किन्तु अवयवानां मेलनानन्तरं यः समुदायः भवति सः समुदायः एकः एव, सः समुदायः एव पदमिति। अतः पदैकत्वे न काचित् हानिः। एवमेव वैयाकरणेषु कौण्डभट्टः अपि मीमांसावदेव स्वसिद्धान्तम् उपस्थापयति। इदमेव वस्तुतः सिद्धान्ते प्राकृतध्वनि धर्म वर्णातिरिक्तस्य निर्विभाग अक्रम स्फोटाख्यः यः शब्दः सः अग्रे वक्ष्यमाणः विद्यते। किन्तु
अस्यांकारिकायां न्यायमतं मीमांसामतं च उपस्थापितं यद् वर्णस्य वर्णपद वाक्य विषये च न्यायशास्त्रस्य कः अभिमतिः अथ च मीमांसाशास्त्रं किं स्वीक्रियते मीमांसाशास्त्रेण किं स्वीक्रियते वर्णपदवाक्यविषये इति प्रतिपादितम्। इदानीम् अग्रिमं पद्यमागच्छति। पदेन वर्णाः विद्यन्ते वर्णेषु अवयवा न च। पदेन वर्णाः विद्यन्ते वर्णेषु अवयवाः न च। वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन। पूर्वस्मिन् पद्ये मीमांसकादि परमतेन पूर्वं सखंड शब्दस्य एकत्वं निरूपितम्। इदानीं वैयाकरणमते शब्दस्य अखंडत्वम् एकत्वं च प्रतिपादयितुमेव इदं पद्यं लिखितं वर्तते यद् पदेन वर्णाः विद्यन्ते इति। अस्य वर्णेषु अवयवाः न च। वर्णेषु यथा अवयवाः न सन्ति। वर्णेषु यथा अवयवाः न सन्ति। अत्र वर्णपदेन ककारादिवर्णः गृह्यते। ककारे वर्णे अवयवः न भवति। अवयव विभाग रहितः वर्णः ककारः इति। अवयव विभाग रहितः ककारः विद्यते। कश्चनपि जनः न वक्तुं शक्नोति यद् ककारे ककारः अवयववान् वर्तते। ककारे अन्यः कश्चनपि अवयवः नास्ति। अवयव विभाग शून्यम् अवयव विभाग शून्यः ककारः इति। यथा तथा पदमपि वर्ण विभाग शून्यमिति तात्पर्यमस्ति। वर्णेषु अवयवाः न च पदे न वर्णाः विद्यन्ते इत्यस्य। परञ्च अत्र अस्ति काचित् विप्रतिपत्तिः। भवतु ककारे वर्णभेदस्य अवयवभेदस्य वा अप्रतीतिः। परञ्च ऋवर्णे एकारवर्णे ऐकार औकारवर्णे वर्णभेदव्यवहारः भवति। तत्र अवयवस्य प्रतीतिः भवति। एकारे अकारः इकारश्च वर्तते। भवतु एकारे अंतर्हितः यः अकारः अंतर्हितः यः इकारः तत्र स्वातन्त्र्येण अकारमादाय इकारं वा आदाय न किमपि कार्यं भवति। किन्तु अकार इकाराभ्यां सम्पन्नः यः एकारः तम एकारम् अचं मत्वैव कार्यं भवति। वर्णभेदाः सन्ति। वर्ण विभागवान् वर्तते एकारः अवयववान् वर्तते एकारः। किन्तु तत्र अवयवमाश्रित्य कश्चन किमपि कार्यं न भवति। काचित् प्रक्रिया न तत्र भवति। किन्तु विचारणीयः वर्तते यद् अकारः यः वर्णः अकारः वर्णः विभागरहितः विभागसहितो वा। सामान्यतया प्रतीयते यद् अकारवर्णः विभागरहितः यथा ककारः विभागरहितः ककारे अन्यः कश्चन अवयवत्वेन वर्णः न प्रतीयते तद्वदेव अकारेपि अन्यः कश्चन वर्णः अवयवत्वेन न प्रतीयते इति स्थूलदृष्ट्या
ज्ञातं भवति। परञ्च सूत्रमस्ति तस्यादितः उदात्तमर्धह्रस्वम्। एकमात्रिकः यः स्वरितः अकारः, एकमात्रिकः यः स्वरितः अकारः ह्रस्वस्वरितः इत्युच्यते। तो ह्रस्वस्वरितः यः अकारः तस्य अकारस्य अर्धमात्रा उदात्ततां लभते। तस्यादितः तस्य स्वरितस्य आदितः अर्धमात्रा उदात्ता भवति। यदि अकारः अवयवभेदरहितः वर्तते तदा कथम् अवयवं मत्वा स्वरितस्य विधानं भविष्यति। किन्तु पाणिनिः यथा दीर्घस्वरितं प्लुतस्वरितं वा उद्दिश्य तस्यादितः उदात्तमर्धं ह्रस्वं, दीर्घस्वरितं प्लुतस्वरितं वा नहीं, दीर्घ अर्धभागस्य उदात्तम् उक्तवान् पाणिनिः, तथा एकमात्रिकस्यापि अकारस्य यः अर्धभागः सः उदात्तं लभते, उदात्ततां प्राप्नोति, तस्य भवत्येव। यदि विभागरहितः तदा कथं सः तस्य अर्धभागः, भागः कथम्, अंशः कथं कर्तुं शक्यते। अतः अवश्यमेव इदं स्वीकर्तव्यं यद् अकारः अवयववान् विद्यते। अकारेपि अवयवः विद्यते किन्तु सः अवयवः न प्रतीयते। अथ च एकमात्रिके अकारे अवयवस्य कल्पना मात्र शास्त्र प्रक्रिया निर्वाहिका एव अस्ति। लोकव्यवहारे अकारः भेदरहितः एव, किन्तु शास्त्रीय प्रक्रियायाम् अकारेपि वर्णेपि भेदः भवति। अतएव टीकाकृतिभिः अस्मिन् पद्ये अस्य पद्यस्य यदा व्याख्यानं कृतं तदा वर्णेषु अवयवाः इति वाक्यम् उद्दिश्य ककारादिवर्णाः गृहीताः आचार्यैः। यतोहि ककारः भेदरहितः, ककारे नान्यः कश्चन अंशः प्रतीयते। अथ च ककारस्य अर्धभागमादाय न हि पाणिनिना किमपि कार्यं किञ्चिदपि कार्यमुक्तं, किन्तु अचवर्णानाश्रित्य पाणिनिना कार्यम् उक्तम्। एवं सति वर्णेपि यदि कश्चन जनः एवं कथयति यद् अहं तु अचवर्णान् एव गृह्णामि, अचवर्णाः तु अवयववान् विद्यते एव, अतः कथम् उच्यते यद् वर्णः विभागरहितः इति। तदा इदमेव वक्तव्यं यद् अचवर्णाः भवन्ति विभागवन्तः, किन्तु सः विभागः मात्र शास्त्र प्रक्रिया निर्वाहकः एव भवति। तं विभागमादाय लोके न किमपि कार्यं भवति, लोके नार्थबोधः भवति। अतः शास्त्रमात्र प्रक्रिया निर्वाहकं विभागमादाय दोषः न दातव्यः। अतः इदमेव स्वीकर्तव्यं यद् वर्णेषु ककारादिवर्णेषु अवयव विभागाः न विद्यन्ते न प्रतीयन्ते। तो यथा ककारादिषु हलवर्णेषु विभागाः न प्रतीयन्ते, अतएव ये संयुक्ताक्षराः सन्ति यत्र विभागाः भवन्ति छत्राज्ञा इति, तत्र तु तकारमादायपि कार्यं भवति, रकारमादायपि कार्यं भवति।
एवमेव जयोर्ज्ञः इत्यत्रापि जय इतुभयम् आदाय कार्यं भवति। कख संयोगे छ इत्यत्रापि वर्णद्वयमादाय कार्यं भवति। अतएव तस्य तेषां वर्णानां गणना वर्णसमामनाय नास्ति। एवं सति वर्णसमामनाय उपदिष्टाः ये वर्णाः वर्णसमामनाय प्रसिद्धाः ये वर्णाः तेषु वर्णेषु यते वर्णाः अवयवविभागरहिताः तेषु वर्णेषु अवयवविभागाः न विद्यन्ते न प्रतीयन्ते। यथा तथा पदेपि वर्णविभागः न विद्यते। यतो हि अस्मन् मते समुदाय अस्मन् मते प्रत्येकात् अतिरिक्तं भवति। समुदाय अतिरिक्तः भवति समुदायः, अवयवात् समुदायः भिन्नः भवति। बहूनि प्रमाणानि तत्र तत्र स्थले विद्यन्ते। भाष्यकारेण च इयं चर्चा चर्चिता अनेकेषु सूत्रेषु व्याख्यान प्रसंगे यद अवयवातिरिक्तः भवति समुदायः, समुदायः अवयवातिरिक्तः भवति। यदा अवयवातिरिक्तः भवति समुदायः तदा घटः इत्यस्मिन् घटिति पदे अवयवाः विद्यन्ते एकैकशः वर्णः तद् भिन्नः एव समुदायः। समुदाये वर्णानां प्रतीतिः न भवति, अवयवात् भिन्नः समुदायः इति। तो पदे वर्णाः न विद्यन्ते अर्थात वर्णरूपं पदं नास्ति। अन्यनये दर्शनान्तरनये वर्णरूपमेव पदं भवति। वर्णस्यैव कृते शब्दत्वव्यवहारः सह एव श्रवणेन्द्रियजन्यज्ञानविषयः। वर्णः एव श्रवणेन्द्रियजन्यज्ञानविषयः, अतः वर्णस्यैव कृते शब्दत्वव्यवहारः। अस्मन् मते वर्णस्य कृते शब्दत्वव्यवहारः न भवति। अतः यथा प्रत्येकेषु वर्णेषु वर्णसमामनायोपदिष्टेषु वर्णेषु न कश्चन भेदः अवयवहीनाः ते वर्तन्ते तदवद पदमपि वर्णविभागरहितम् एवमेव वाक्यमपि वर्णपद विभागरहितम् एव। एवं रीत्या तदेव कथयति पदानां वाक्यात् पदानां अत्यन्तं प्रविवेकः न कश्चन। अर्थात ध्वनि रूप वर्णक्रम व्यंग्यानां भेदज्ञानं नास्ति। स्वगत सजातीय विजातीय भेदज्ञानेषु अन्यतममपि भेदज्ञानं न विद्यते, किंतु अत्यन्तम् अभेदज्ञानमेव नास्ति। वाक्ये पदरूपावयवः अवयवावयव विभागस्य भेदे सत्येव कल्पना भवितुं शक्नोति। एवं सति अस्याः कारिकायाः यदि निष्कर्षरूपेण कश्चन सिद्धान्तः वक्तुम् इहे चेत् वक्तुं सिद्धान्तः वक्तुम् इष्यते चेत् तदा सः सिद्धान्तः अयं भवितुमर्हति यद् नैयायिकानामत्र किं तात्पर्यम् अर्थात् कार्यशब्दवादे वर्णानाम् अभिव्यक्ति वर्णानां ज्ञानं कथं, वर्णानां कार्यशब्दवादे वर्णानाम् उत्पत्तिः कथं, नित्यशब्दवादे वर्णानाम् अभिव्यक्तिः कथं, एवं च उभयोर्मध्ये अस्माकं किं मतं। तत्र इदं वक्तुं शक्नुमः यद् ऋलि इत्यादि वर्णेषु यद्यपि रेफः लकारश्च
रेफलकारादि सदृशाः अवयवरूपवर्णाः यद्यपि प्रतिभासमानाः सन्ति किन्तु वर्णानां प्रतिभासमानत्वेपि वस्तुतः न सन्ति ते। एवमेव पदेषु वर्णानां विभागस्य प्रतिभासः भवति, वस्तुतः नास्ति, प्रतिभासः भवति। पदेषु प्रतिभासमानानामपि अवयवरूपवर्णाः वस्तुतः न सन्ति। एवमेव वाक्येषु च अवयवरूपाणि पदानि प्रतिभासन्ते किन्तु वस्तुतः पदानि न तत्र सन्ति। यथा दर्पणोदकादिषु प्रतिबिंब प्रतिभासे मुखचंद्रादि प्रतिबिंब सत्वं वस्तुतः उपजायते। सत्यपि तस्य बिंब तुल्यत्वेपि, सत्यपि तस्य बिंब तुल्यत्वे दर्पणं विद्यते, उदकं विद्यते, तत्र बिंब रूपं विद्यते मुखं, प्रतिबिंब रूपं च विद्यते यद प्रतीयते। तत्र मुखचंद्रादि प्रतिबिंब सत्वं उपजायते तु, किन्तु तत्र भेदः नास्ति, अभेदः एव। बिंब प्रतिबिंबयोर्मध्ये अभेदः एव, अर्थात भेदस्य तत्र प्रतीतिर्न जायते। प्रतिभासः भवति भेदस्य, वस्तुतः भेदः नास्ति। एवमेव स्फोटे प्रतिभासमानाः अपि ध्वनिधर्माः, स्फोटे ध्वनिधर्माणां प्रतीतिः भवति, वर्णपदवाक्यक्रमरूपाः, किन्तु वस्तुतः तत्र वस्तुतः भेदः नास्ति, भेदस्य प्रतिभासत्वमेव। एवमेव नानावर्णप्रतिपत्तेः, नानावर्णानां ज्ञानस्य उपायतया नानावर्णविषयस्य प्रयत्नस्य भेदात् व्यञ्जकस्य ध्वनेर्भेदे तत्तद नानावर्णप्रतिपत्तिः यद्यपि उपजायते। तात्पर्यमिदमस्ति, यदि नानावर्णानां ज्ञानं भवति, नानावर्णज्ञाने नानावर्णविषयः प्रयत्नः अपि, प्रयत्नभेदात् व्यञ्जकध्वनेर्भेदः, व्यञ्जकध्वनिभेदे तद्तद् नानावर्णानां प्रतिपत्तिः ज्ञानं जायते। तद्वदेव पदप्रतिपत्तेः उपायतया, एवमेव पदप्रतिपत्तेः पदज्ञानस्य उपायभूतः किं वर्तते, पदात् अपोद्धृतानां शास्त्रकृतकल्पितानां तावतां वर्णानां समुदाय विषयस्य प्रयत्नस्य भेदात् व्यञ्जकध्वनेर्भेदे सति पदे वर्णरूप अवयव विभाग प्रतिपत्त्या पदस्य एकस्य प्रतिपत्तिर्भवत्येव, नास्ति यत्र कश्चन संदेहः। एव अपि च यथा वर्णे स्वगत भेदः नास्ति, यतोहि भेदः द्वयोर्मध्ये भवति, भेदः द्वयोर्मध्ये भवति। एकस्मिन् भेदव्यवहारः न कर्तुं शक्यते, अतः वर्णे स्वगत भेदः स्वस्मिन् भेदः न भवितुमर्हति, भेदस्य उभयनिष्ठत्वात्। तो भेदस्य यदा उभयनिष्ठत्वं तदा स्वस्मिन् स्वस्य भेदः न धर्तुं शक्यते। अतः यथा वर्णे स्वगत भेदः नास्ति, तथा पदेपि स्वगत वर्ण रूप अवयव भेदः नास्ति। एवमेव वाक्यस्य यद् ज्ञानं भवति
तद्ज्ञानस्य उपायं किमस्ति यद पदभेदः वाक्यात् अपोद्धृतानां शास्त्रकृतकल्पितानां पदानां समुदायस्य प्रयत्नस्य भेदात् व्यञ्जक ध्वनेर्भेदेन वाक्ये पदविभागज्ञानेन वाक्यैकत्वस्य प्रतिपत्तिः ज्ञानं जायते एव। सिद्धान्तरूपेण इदं वक्तुं शक्नुमः यद् यथा पदे न वर्णविभागः तथा वाक्येपि न स्वगत पदरूप अवयव विभागः किंतु विभागः प्रतिभासमात्रमेव। वस्तुतः विभागः नास्ति, विभागस्य यो हि प्रतिभासः भवति सः प्रतिभासः अज्ञानात् मिथ्या एव। यथा सुक्तिः न रजतम् किंतु सुक्तौ यद रजतस्य प्रतिभासः सह तत्प्रतिभासात्मकं ज्ञानं मिथ्या एव भवति। एवमेव पदे न हि वर्णभेदः यस्य वर्णभेदस्य प्रतिभासः भवति, यह वर्णभेदः प्रतिभासते वस्तुतः सह प्रतिभासः मिथ्या एव। एवं सति इदन्तु मतं वैयाकरणानाम्। येषां मते वर्णः अनित्यः, शब्दः अनित्यः, शब्दः कार्यः विद्यते, तन्मते क्षणप्रध्वंसिनां वर्णानाम् एककाले अवस्थानासंभवेन समुदाय असिद्ध्या समुदायनिष्ठमेकत्वमादाय एव तदेव इदं पदमिति पदैकत्वप्रत्ययस्य सोऽयङ्गकारः इति एकत्वप्रत्यभिज्ञायाश्च उपादान असंभवेन मीमांसकाः तदनुसारिणश्च तदसिद्धान्तानुयायिनश्च पदानां वर्णानां वाक्यानांच नित्यत्वं विभुत्वञ्च स्वीकुर्वन्ति। एवमेव दिनान्तर अनुभूते अपरस्मिन् दिने अनुभूतेन अधुना अनुभूयमानस्य सोऽयमिति प्रत्यभिज्ञया क्षण विनाशित्वस्य खण्डनेन तावत्कालस्थिरत्वे सिद्धे नित्यत्वं सर्वदेशेषु उपलम्भात् विभुत्वञ्च भवति वर्णानां मीमांसकानां मते। एवञ्च गकारः उत्पन्नः इत्यादि यद् ज्ञानं भवति, गकारः उत्पन्नः वर्णः उत्पन्नः इत्याकारकं यद् ज्ञानं तत्तु वर्णस्य नास्ति। उत्पत्तिरूपः धर्मः वर्णस्य नास्ति, किन्तु वर्णाभिव्यञ्जक ध्वनेः अयं धर्मः वर्णाभिव्यञ्जक ध्वनेरयं धर्मः उत्पत्तिः विनाशः ध्वनेः भवति। येन ध्वनिना अभिव्यक्तः यः वर्णः तस्य वर्णस्य नोत्पत्तिः न वा विनाशः। अतः उत्पत्तिः विनाशश्च इमौ द्वौ धर्मौ ध्वनेरेव विद्यते न तु शब्दस्य। अतः ध्वनिरेव अनित्या, ध्वनिः एव अनित्यः, शब्दः अनित्यः नास्ति इति वैयाकरणानां तर्कः। एवमेव यद्यपि ध्वनिरपि नित्यः इति
केचन जनाः प्रतिपादयन्ति ते जनाः कथयन्ति स एव अयं शङ्खध्वनिः इत्यपि प्रत्यभिज्ञा भवति। तो सा एव अयं शङ्खध्वनिः इत्याकारिका या प्रत्यभिज्ञा तया प्रत्यभिज्ञया ध्वनीनामपि नित्यत्वं भवितुं शक्नोति, किन्तु ध्वनि कारण यदि ध्वनीनामपि नित्यत्वं तदा ध्वनेः कारणं किमस्ति? तो ध्वनेः कारणमस्ति वायु संयोगः। ध्वनेः कारणं तत्तदस्थानेषु वायु संयोगः। तत्तदस्थानेषु वायु संयोगेन वर्णः अभिव्यज्यते। अतः अनित्यत्वधर्मः विनाशश्च ध्वनेरपि नास्ति, किन्तु वायु संयोगेषु वर्तते। वायोः संयोगः यः भवति यस्मिन् स्थाने तस्य संयोगस्य उत्पत्तित्वं विनाशश्च धर्मः संयोगस्यैव भवति न ध्वनेः। एवं सति ध्वनि अभिव्यंग्यत्वरूप परंपरा संबंधेन वायु संयोग निष्ठम उत्पत्त्यादिकं वर्णेषु आरोप्यते। आरोपः भवति। उत्पत्त्यादि धर्मः वस्तुतः वर्णानां नास्ति। वर्णनिष्ठत्वं जन्यत्वं विनाशित्वं च विनष्टत्वं च न वर्तते, किंतु ध्वनिजनक वायु संयोगस्य ध्वनिजनकः यः वायुः तद् वायु संयोगस्य उत्पत्तिः भवति, नाशश्च भवति। अतः परंपरा संबंधेन ध्वनिकारणीभूतः यः वायुः तद् ध्वनिकारणीभूतः यः संयोगः तस्मिन् संयोगे उत्पत्तित्वरूपः धर्मः वर्तते। विनाशित्वरूपश्च धर्मः विद्यते। सः तस्यैव धर्मस्य परंपरा संबंधेन शब्देषु वर्णेषु आरोप्यते। आरोपो वा भवति। तस्यैव वस्तुतः न ध्वनेः अनित्यत्वं न वा शब्दस्य पदस्य वा अनित्यत्वम्। अपि च अयं सिद्धान्तः वेदान्तेऽपि आगतः। अत्र एकः प्रसङ्गः भामतीकारेण उक्तम्। एकस्मिन् प्रसङ्गे तारत्वादि वायुनिष्ठं वर्णेषु आरोप्यते इति भामती ग्रन्थः। तारत्वादि वायुनिष्ठं वर्णेषु आरोप्यते, अर्थात तारत्वादि यः धर्मः अनित्यत्वादि यः धर्मः सः नित्यत्वादि धर्मः वायौ विद्यते। वायुनिष्ठः यः अनित्यत्वधर्मः तस्य अनित्यत्वधर्मस्य आरोपः वर्णे भवति इति शाङ्करभाष्ये देवताधिकरणे उक्तम्। एवमेव विश्वजनीनम् इदं ज्ञानं वर्तते। सर्वेपि जनाः शिक्षिताः स्युः अशिक्षिताः वा स्युः, सर्वे जनाः इदमेव कथयन्ति यद् अहं वर्णम् उच्चारयामि, अयं जनः वर्णम् उच्चारयति, अयं जनः कथयति। न कुत्रापि व्यवहारः भवति यद् अयं जनः वर्णम् उत्पादयति। द्वयोर्मध्ये परस्पर यः वार्तालापो भवति तस्मिन् वार्तालापेपि अयमेव व्यवहारः जायते यद् अयं जनः अपशब्दान् उच्चारणं कृतवान्, अपशब्दानाम् उच्चारणं कृतवान्।
अपशब्दान उच्चारितवान न तु अपशब्दानाम उत्पत्तिः कृता इति व्यवहारः साधु शब्दानाम उत्पत्तिः कृता इति व्यवहारः। अतः वर्ण विषये एवं सति वर्ण विषये सर्वदा उच्चारणस्यैव व्यवहारः भवति, उत्पत्तेः व्यवहारः न भवति। यद्यपि न्यायसूत्रे उक्तं वर्तते कृतकवद उपचाराच्च अनित्यत्ववद व्यवहारः शब्दकारी अयं माणवकः शब्दं मा कुरु इत्यादि स्थले, तथापि वर्णः अस्मन्मते नित्यः अस्मिन् मते अनित्यः नास्ति किन्तु नित्यः एव वर्तते। इदमेव तात्पर्यमस्ति अस्य पद्यस्य। अपि च सुक यह पक्षी भवति सः अपि शब्दान् उच्चारयति, सारिका या पक्षी भवति सः अपि शब्दान् उच्चारयति, किन्तु नवनव शब्दानाम् उच्चारणं भवति, तथापि तत्तद् उच्चरितत्व अनुमापकमेव विजाति वायु संयोग व्यंग्यानि एव भवन्ति। वस्तुतः शब्दस्य उत्पत्तिः न भवति। वयं सर्वैः अस्माभिः सर्वैः अनुभूयते, अनुभवामः वयं शब्दः नित्यः एव भवति, शब्दः अनित्यः न भवति। इदमेव तात्पर्यम् अस्य पद्यस्य। यद्यपि अस्मिन् पद्ये वृत्तिग्रन्थे वाक्यपदीयस्य या वृत्तिटीका वर्तते तस्यां वृत्तिटीकायां विपुलः विचारः अधिकः विचारः वर्तते, किन्तु एकस्मिन्नेव दिने कारिका संबद्धं वैयाकरण सिद्धांत संबद्धं सर्वेषां विचाराणाम् उपस्थितिः स्यात्, समेषां विचाराणाम् उपस्थापनं स्यात् इत्यपि न संभवम्। अतः कारिकायाः यद् रहस्यमस्ति भर्तृहरिणा अनया कारिकया किं प्रतिपादयितुमिष्यते, कं सिद्धान्तं वक्तुमिच्छति इति मनसि निधाय कारिकायाः यद् रहस्यं पद्यस्य यद् रहस्यं यत् प्रतिपादयितुमिच्छति तदहम् उपस्थापितवान्। पुनः यदा कदाचित् प्रसंगः भविष्यति तदा शब्दानां वर्णानां वाक्यानां वा नित्यत्वविषये अनित्यत्वविषये वा स्वातन्त्र्येण कदाचित् चर्चा भविष्यति। धन्यवादाः। अस्मिन् गणे ये आचार्याः अत्र संयुक्ताः सन्ति, अहं समेषाम् आचार्याणां कृते हृदयेन कार्तज्ञं बिभर्मि, प्रणामाञ्जलिं च विनिवेदयामि। कश्चन साहराम त्रिपाठी इति महोदयाः सन्ति, अहं न परिचिनोमि। अवश्यमेव महोदयाः स्वकीयं परिचयं प्रेषयन्तु मम फेसबुक गणे अथवा अन्येन केनचित् माध्यमेन स्वकीयं परिचयं प्रेषयन्तु महोदयाः। परिचयः भविष्यति चेत् आनन्दानुभूतिः।